येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अत्र स्थानिपदादेशो नल्विधौ इति सूत्रम् अस्माभिः दृष्टमासीत्। तत्र दलकृत्यानि चर्चितानि। तत्र आदौ तावत् स्थानिवत् इत्यत्र वद्ग्रहणं किमर्थं कृतम् इति तु ज्ञातं खलु। इदं सूत्रम् अथवा अस्मिन् सूत्रे यदि वत् प्रत्ययः नास्ति, वति प्रत्ययः नास्ति, स्थानिवत् आदेशः इति नास्ति, केवलं स्थानी आदेशः अनल्विधौ इति एतावत् सूत्रमासीत्, तर्हि कः दोषः भवति, संज्ञासंज्ञभावः भवति। तेन यत्र यत्र स्थाने निर्दिश्यते तत्र आदेशस्य कार्यं भवति, स्थानिनः कार्यं न प्राप्नोति इति कृत्वा तत्र स्थानिवत् इति वद्ग्रहणं कृतम् इति दृष्टम्। इदानीं द्वितीयः आक्षेपः, स्थानिवत् इति एतावदेव सूत्रं भवतु, किमर्थम् आदेशग्रहणं, कुतः अयं प्रश्नः? यतः स्थानीपदं सम्बन्धवाचकं पदं खलु। स्थानी कदा उच्यते? यदा तस्य आदेशः कश्चित् भवति। यथा गुरुः कदा भवति? यदा शिष्यः भवति, शिष्यसत्त्वे गुरुः। मातापितरौ कदा भवतः? यस्य सन्ततिर्भवति, ययोः सन्ततिर्भवति तदा सतिपुत्रे मातापितरौ, सतिशिष्ये गुरुः, सति आदेशे स्थानी। एवं च विनापि आदेशपदं तत्र स्थानिवत् भवति अनल्विधौ इति एतावति उच्यमाने आदेशस्यैव स्थानिवद्भावः इति तु सम्बन्धवाचकत्वात् स्थानिशब्दस्य सिद्ध्यति विनापि आदेशग्रहणं तत्र इष्टसिद्धिर्भवति। किमर्थम् अयम् आदेश इति पदस्य उपन्यासः किमर्थम् इति कृत्वा मनसि पृच्छति, आदेशग्रहणं किम् इति। अस्य समाधानमुच्यते, आनुमानिकस्यापि आदेशस्य स्थानिवद्भावो यथा स्यात्। उदाहरणार्थं पचतुः, पचतु, क्षम्यतां, पचतु। अत्र एरुः इति सूत्रम्। एरुः इति सूत्रं दृष्टं वा? किं करोति इदं सूत्रम्? एरुः कुत्र? लोट्लकारे। लोट्लकारस्य इकारस्य, लोट्लकारसम्बन्धी इकारस्य किं भवति? उकारादेशो भवति। अत्र वस्तुतः स्थानी कः इति चेत् स्थानी तावत् तेः इति, तेस्तुः इति वक्तव्ये एरुः इति करोति सूत्रकारः। अवगतं वा? तत्र सूत्रं पश्यन्तु, कुत्र अस्ति इदं सूत्रम्? अत्र तृतीयाध्यायस्य चतुर्थपादस्य 86तमं सूत्रं। तत्र लोटो लङ्वत्, तस्य अनन्तरम् एरुः। लोटः एः उः इति अक्षरतः अस्माभिः अयमर्थः प्राप्यते, परन्तु वस्तुतः अत्र एः इति एकारः स्थानी नास्ति। वस्तुतः अत्र तेः इति, ती इत्यस्य षष्ठी विभक्तिः तेः, तत्स्थाने
उकारादेशः उकारादेशः न अपि तु तत्र तु इति आदेशः तेः तुः इति अरे एतत् कथम् इति चेत् अत्र उच्यते अत्र यद्यपि उच्चारणम् इकारस्य स्थानिरूपेण षष्ठ्यन्ततया एः इति आदेशः उकारः परन्तु तत्र स्थानी आदेशौ कौ अत्र इति चेत् एः इति न अपि तु तेः इति स्थानी तुः इति आदेशः तेः तुः तेस्तुः इति रूपम् अत्र तेस्तुः इति आनुमानिकः साक्षादुच्चारितः कः एः उः इति अवगतं वा साक्षादुच्चारितस्तावत् इकारः स्थानिरूपेण आदेशः उकारः परन्तु अत्र अनुमानेन किम् अवगम्यते इति चेत् अत्र इकारः न अपि तु ति इति तकारसहितः इकारः ति प्रत्ययः प्रत्ययस्य स्थाने प्रत्ययादेशः अवगतं वा प्रत्ययस्य स्थाने प्रत्ययादेशः ति इति प्रत्ययस्य स्थाने तु इति प्रत्ययस्य आदेशः क्रियते अवगतं वा एवं च आनुमानिकः ति इति उच्चारितस्तावत् एः इति एवम् अत्रापि स्थानिवद्भावेन अस्य तिङ्त्वं यथा स्यात् अवगतं वा तर्हि कः दोषः भवति एवम् एरुः इति साक्षात् स्वीकारे किम् अत्र हानिः का इति चेत् इकारस्य स्थाने उकारादेशः कृतः परन्तु किं भवति सः इकारः तिङ् नास्ति तत्स्थाने आदिष्टः सोऽपि तिङ् न भवति तिङन्तम् इति वक्तुं न शक्यते खलु सुप्तिङन्तं पदम् इति उच्यते सुबन्तं तिङन्तं च पदसंज्ञं स्यात् तिङ् किम् अत्र तिङ् प्रत्ययः कः ति ति इति तिङ् तस्य किं भवति आदेशो भवति तस्य पदसंज्ञा अस्ति तदन्तस्य पदसंज्ञा अस्ति तिबन्तस्य पदसंज्ञा अस्ति इदानीं ति इति इकारस्य इकारान्तस्य पदसंज्ञा भवति इदानीं स इकारः किं जातः उ इति रूपेण परिवर्तितः एरुः इति इदानीं ति इत्यत्र ति अन्तस्य पदसंज्ञाया अस्ति सः तु अन्तस्य न स्यात् संरूपम् इति न्यायेन अतः अत्र वस्तुतः इकारस्य स्थाने उकारादेशः न अपि तु ति इति तिपः एव तु इति आदेशः एवं च तिपादेशः तिब्वत् इति कृत्वा तिङन्तं पदम् इति सिद्ध्यति अवगतं वा अवगतं वा एवं च अत्र साक्षात् इति वक्तुं शक्यते प्रायः अवगतम् इति वक्तुं शक्यते एवं एवं वा पुनः वदामि इदानीं सुप्तिङन्तं पदम् इति उच्यते खलु सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति उच्यते अत्र पचति इति आसीत् पूर्वं लोट्लकारस्य एरुः इति सञ्चारात् पूर्वं पचति इति रूपम् आसीत् खलु लोट्लकारे पचति इति आसीत् तस्य तिमन्त इकारान्तस्य पचति इति शब्दस्य पदसंज्ञा अस्ति सुप्तिङन्तं पदम् इदानीम् एवं क्लुप्तस्य पदसंज्ञा पचति इति इकारान्तस्य पदसंज्ञा अस्ति इदानीं तस्य इकारस्य स्थाने उकारादेशः क्रियते एरुः इति सूत्रेण लोट्लकारसम्बन्धी यः इकारः तस्य स्थाने उ इति आदेशो भवति इति कृत्वा पचतु इति जातः इदानीम् अस्य पदसंज्ञा वक्तुं शक्यते वा न स्वस्वरूपं शक्यते वा स्वरूपम् इति न्यायेन न इकारान्तस्य पदसंज्ञा आसीत् पचति इति तिबन्तं तस्य तिङन्तं तस्य पदसंज्ञा अस्ति इदानीं पचतु इति तिङन्तं नास्ति अरे
इकारस्य स्थाने उकारादेशः इकारः तिङ् नास्ति खलु इकारः पचति इति ति इति तिङ् तस्य अवयवः इकारः तिङ् संज्ञकः अस्ति वा न नास्ति एवं च एकदेशस्य यदि आदेशः क्रियते तदा स्थानिवद्भावेन तिङ् त्वं तु इति रूपे आरोपितुं न शक्यते सत्यं सत्यं खलु ति इति तिङ् यदस्ति तत् कस्य अस्ति इकारान्तस्य तिङ् संज्ञा तिङ् इकारान्तं यदस्ति तदेव तिङ् तदन्तस्य पदसंज्ञा इदानीम् इकारान्तता नास्ति इकारस्य स्थाने उकारादेशः कृतः अतः कथं पदसंज्ञस्य तिङन्तम् इति कृत्वा पदसंज्ञा कथं स्यात् तत्र इदानीम् अतः उच्यते अत्र यद्यपि एरुः इति सूत्रं परन्तु अत्र तेस्तुः इति वक्तव्यम् आसीत् सूत्रकारेण उच्चारितस्थाने तावत् एः इति इकारः परन्तु आनुमानिकः कः अत्र इति चेत् तेः इति ति इति षष्ठ्यन्तं तेः तेः तुः इति आदेशः अवगतं वा तेः तुः इति अत्र एवं किमर्थं क्रियते अन्यदपि तत्र कारणं वर्तते इदानीं लोट्लकारस्य रूपाणि वदन्तु भवानि सरि भवतु भवतां भवन्तु अग्रे भवतः सरि भवतं भवत उत्तमपुरुषस्य भवामि इदानीम् एरुः इति सूत्रम् उत्तमपुरुषस्य एकवचने किमर्थं न सञ्चरति भवानी इति भवानु इति किमर्थं न भवति तस्य ईकारः सूत्रेण नि आदेशे कृते नि इति आदेशे कृते पुनः एरुः इति किमर्थं न सञ्चरति तत्र अस्ति वा एवं दोषः क्लेशः अस्ति वा सत्यं ति इत्यत्र तु इति भवति अन्ति इत्यत्र यः ति अस्ति तस्यापि अन्तु इति भवति एवं नि इति मेर्निः इति नि आदेशे कृते पुनः किमर्थम् एरुः इति सूत्रस्य सञ्चारः न भवति उच्यते अत्र वस्तुतः उच्चारितस्थाने इकारः परन्तु आनुमानिकः स्थाने कः इति चेत् ति इति ति इति आनुमानिकस्थाने इदानीं ति इति कुत्र कुत्र लभ्यते एकवचने बहुवचने च लभ्यते ति इति रूपं ति अन्ति वस्तुतः अत्र ति इति अस्ति एवं वा तकार इकारः तकार इकारौ तावत् एकवचने प्राप्नुतः एवं बहुवचने परन्तु उत्तमपुरुषस्य एकवचने ति रूपं नास्ति खलु नि इति रूपं तेन अत्र मेर्निः इति नि आदेशे कृते पुनः उत्वं न भवति उकारादेशः न भवति इदम् एकं समाधानं मुख्यं समाधानं किं मेर्निः इत्यत्र नि आदेशे कर्तव्ये मेर्नुः इत्येव स्यात् इति कृतं स्यात् सूत्रकारेण तथा न कृतम् आदेशं शास्ति खलु मेर्निः इति शास्ति मी इत्यस्य नि आदेशो भवति इति शास्ति वस्तुतः आदेशः एव करोति आदेशमेव शास्ति आदेशे कर्तव्ये मेर्नुः इत्येव स्यात् सूत्रकारः मेर्नि इति कृत्वा पुनः एरुः इति शास्ति चेत् तर्हि प्रक्रिया गौरवं भवति अरे भवन्तः आदेशमेव कुर्वन्ति आदेशम् एवं कुर्वन्तु उकारान्तम् आदेशं कुर्वन्तु मेर्नु इति एकस्य सूत्रस्य आधिक्यं किमर्थम् इत्यपि एकं समाधानं वर्तते इदमपि एकं कारणम् एरुः इत्यत्र एरुः इत्यत्र ति इति आनुमानिकः स्थाने अतः मेर्निः इत्यत्र नि इत्यस्य नु इति आदेशः न भवति अवगतं वा एवं च आनुमानिकस्यापि आदेशस्य
स्थानिवद्भावो यथा स्यात् पचतु। अत्र आनुमानिकः कः? ति। उच्चारितः कः? एः। ईदृशस्यापि आदेशस्य मुख्य आदेशग्रहणं कुत्र स्यात्? यत्र साक्षादुच्चारितः आदेशः, यत्र च साक्षादुच्चारितः स्थानी, तत्र विनापि आदेशग्रहणं स्थानिवत् इति पदव्यवहारेण इष्टं सिद्धं भवति। परन्तु यत्र आनुमानिकः स्थानी, आनुमानिकश्च आदेशः, अत्र आदेशोऽपि आनुमानिकः खलु, अनुमीयते। किमिति? तु इति उच्चार्यते, परन्तु तु इति अनुमीयते। एवम् आनुमानिकस्यापि आदेशस्य, आनुमानिकस्यापि स्थानिनः किं भवति? स्थान्यादेशः अत्रापि स्यात्। स्थान्यादेशभावः, तत्र स्थानिवद्भावः, स्थानिवद्भावः स्यात्। ईदृशस्य आनुमानिकस्यापि आदेशस्य स्थानिवद्भावः यथा स्यात् इत्येवमर्थं पचतु। एरुः इत्यादिषु आदेशग्रहणं कृतम्। तत्र न स्थानिवद् आदेशो नल्विधौ इत्यत्र आदेशग्रहणं कृतम्। अवगतं वा? अस्तु, इदमेकं प्रयोजनम्। आदेशग्रहणं किमर्थं? यत्र मुख्य आदेशः भवति तत्रैव स्थानिवत् इत्यनेन इष्टसिद्धिर्भवति। यत्र आनुमानिकः आदेशः भवति तत्रापि स्थानिवद्भावः यथा स्यात् इत्येवमर्थं पुनः आदेशग्रहणं कृतं। स्थानिवत् आदेशः इति। इदानीं सूत्रस्य पूर्वार्धः ज्ञातः, स्थानिवदादेशः इति। एवं वा? आम्। अस्यैव सूत्रस्य उत्तरार्धः अवशिष्यते, अनल्विधौ इति। ये जो लास्ट पॉइंट जो स्थानिवद आदेशो नल्विधौ, आदेश शब्द इसलिए है कि आनुमानिक आदेश ग्रहण में भी यदि हम इस सूत्र में आदेश इस शब्द का उच्चारण नहीं करेंगे, तो भी हमें आदेश का ही यहाँ पर प्राप्ति होगी, क्योंकि स्थानीय जो शब्द है ये सापेक्ष है। करेक्ट। है ना? स्थानीय कहेंगे तो वहां पर कोई आदेश होगा, बिना आदेश कोई स्थानीय होगा नहीं। करेक्ट। तो इस आधार पर उन्होंने सवाल पूछा था कि आप आदेश ग्रहण क्यों कर रहे हैं? केवल स्थानीय शब्द से ही स्थानिवत क्या होगा? स्थानिवत आदेश ही होगा। हाँ, तो आदेश शब्द का उच्चारण क्यों कर रहे हैं? सूत्र में आदेश शब्द का उपयोग क्यों है? ये प्रश्न पूछा था। तो समाधान में बताया, अगर यहाँ आदेश पद का ग्रहण नहीं करेंगे तो जहां पर शुद्ध उच्चारण होगा आदेशों का, हाँ, उच्चारित स्थानी, प्रत्यक्ष स्थानी जो होंगे या प्रत्यक्ष आदेश जो होंगे, वहीं पर स्थानिवत भाव होगा। ये जो आनुमानिक आदेश है, उच्चारण तो ऊ का है, परंतु हम अनुमान कर रहे हैं तो उच्चारण ई का है स्थानी, परंतु अनुमान कर रहे हैं ते। ती शब्द का उच्चारण, ती शब्द का अनुमान कर रहे हैं, इसलिए तू शब्द का आदेश में अनुमान कर रहे हैं। तो ये जो स्थानीय और आदेश हैं जो आनुमानिक है, साक्षात उच्चारित नहीं है। तो गौण हो गए ये दोनों। आनुमानिक जो आदेश और स्थानीय जो हैं, ये गौण आदेश और स्थानीय है। जो मुख्य व्यवहार है जहां पर साक्षात उच्चारण करते हैं सूत्र का, आकार के स्थान में दीर्घ होगा, इकार के स्थान में यण होगा, ऐसे जो आदेश करते हैं साक्षात उच्चारण, वो जो है वो प्रत्यक्ष कहलाए और वो मुख्य कहेंगे। तो गौण भी है, कुछ मुख्य भी हैं। गौण आदेश और स्थानीय जो है वो एरुह, मुख्य आदेश जो है जैसे इको यणचि। तो गौण और मुख्य दो एक साथ मिले हों तो वहां पर केवल मुख्य का ही ग्रहण होगा। गौण जो आदेश और स्थानीय है उनका ग्रहण नहीं हो पाएगा। गौण मुख्य जो हो, मुख्य कार्य संप्रत्ययः इति। तो ये जो गौण है, जो आनुमानिक जो स्थानीय है, आनुमानिक जो आदेश है, वहां भी स्थानीयवत भाव हो, इसीलिए स्थानीयवत आदेश का प्रयत्न किया उन्होंने। आदेश, आदेश यानी येन केन रूपेण आदेशः, साक्षात् उच्चारितो वा भवतु आनुमानिको वा भवतु आदेशः, सर्वः आदेशः स्थानीयवत् भवति।
आम् एवमर्थम् आदेशग्रहणं पुनः उच्चारितम्। आम् अवगतं वा? अवगतम्। ऐसे अब इदानीं क्षम्यताम्, इदानीं सूत्रस्य उत्तरार्धः कः? अनल् विधौ स्थानिवत् आदेशः, एतत् सर्वं दृष्टं। स्थानिवत्, तत्र वत्करणं किमर्थं, वति प्रत्ययः किमर्थम्, आदेशपदस्य उपन्यासः किमर्थं, स्थानी शब्दस्य उपन्यासः किमर्थं, सर्वं दृष्टम् अस्माभिः, एवं वा? इदानीम् अनल् विधौ इति सूत्रस्य अपरो भागः वर्तते। अनल् विधौ, अनल् विधौ नाम सूत्रस्य पूर्वार्धः स्थानिवत् आदेशः, उत्तरार्धं ज्ञास्यामः अनल् विधौ इति। अलाश्रयो विधिः अल् विधिः, न अल् विधिः अनल् विधिः, तस्मिन् अनल् विधौ। अत्र स्थान्याश्रये कार्येषु स्थान्यलाश्रय कार्येषु कर्तव्येषु किं न भवति, स्थानिवद्भावो न भवति इति सूत्रार्थः पठितः। तत्र स्थान्यलाश्रय इति उच्यते खलु, तद् व्याख्यायते इदानीम्। अलाश्रयः विधिः अल् विधिः, न अल् विधिः अनल् विधिः, तस्मिन् अनल् विधौ। अत्रापि अलाश्रयः विधिः इति उच्यते, मध्यमपदलोपी समासः। मयूरवंशकादित्वात् मध्यमपदलोपी समासः आश्रितः। आश्रय शब्दस्य लोपः क्रियते। अल् आश्रयः विधिः, अला अल् विधिः, आश्रय शब्दस्य लोपः। एवं किमर्थं कृतम्? आश्रय शब्दस्य लोपं कृत्वा अल् विधिः इति किमर्थं समासस्य आश्रयः, मध्यमपदलोपी समासस्य आश्रयः किमर्थम्? अन्यः मार्गः नासीत् वा? अलः विधिः अल् विधिः इत्येवं कृत्वा षष्ठी समासोऽपि वक्तुं शक्यते खलु। अल् सम्बन्धी विधिः इति कृत्वा वक्तुं शक्यते खलु। एवं किमर्थं तत्र मध्यमपदलोपी समासः आश्रीयते इति पृच्छति। एवं हि सति अत्र बहुविधसमासस्य अर्थः कर्तुं शक्यते। यश्च अलिविधिः, तत्र अलिविधिः सोऽपि अलाश्रयः एव भवति खलु। अलिविधिः नाम अल् परतः यः विधिः, अल् परतः यः पूर्वस्य कार्यं भवति, तत्र स्थानिवद्भावो न भवति। तत्र विधेः निमित्तं किम्? अल् अस्ति वा? एवं परसप्तमी। अतः परसप्तमी, अलि परतः पूर्वस्य विधिः। तत्र अलम् आश्रित्य खलु विधीयते। अल्वर्णं निमित्ततया आश्रित्य तत्र अलं निमित्ततया आश्रित्य विधिः विधीयते। अतः अलिविधिः अपि अलाश्रयो विधिः इति वक्तुं शक्यते वा? एवं एवमेव अलः विधिः, अलः इत्यत्र षष्ठी विभक्तिः, अलः स्थाने विधिः इति। अलम् आश्रित्य, स्थानिरूपेण आश्रित्य तत्र कश्चित् विधिः क्रियते। तत्र अलः विधिः इत्यत्रापि अलाश्रयः अस्ति वा? अलं स्थानिरूपेण आश्रित्य तत्र विधिः विधीयते। अतः अलः विधिः अपि अल् विधिः, अलाश्रयो विधिः इति वक्तुं शक्यते वा? एवमेव अलः परस्य विधिः, पंचमे तत्पुरुषः, अलः परस्य उत्तरस्य विधिः। तत्रापि अल्वर्णम् आश्रित्य पूर्वतया आश्रित्य तत्र परस्य किमपि विधानं क्रियते। अलं निमित्तीकृत्य परस्य किमपि विधीयते। तत्रापि अलाश्रयः विधिः वक्तुं शक्यते वा? सत्यम्। एवमेव अलाविधिः, अल् इत्यत्र यः गुणः भवति, अल् इत्युक्ते अत्र अलाश्रयः यः गुणधर्मः भवति, उदात्तः, स्वरितः, अथवा तत्र एते अन्ये सन्ति खलु, विसर्जनीयः, जिह्वामूलीयः, सानुनासिकः, निरुनासिकः, एवं ते सर्वे अल् धर्माः। तया विधिः विधीयते, तत्रापि अलाश्रयो भवति। एवं यश्च अलिविधिः, यश्च अलो विधिः, यश्च अलः परस्य विधिः, यश्च अलाविधिः, सर्वश्चासौ अलाश्रयः इति सर्वत्र प्रतिषेधः सिद्ध्यति। कदा? यदा वयं
समासम् एवं कुर्मः, मध्यमपदलोपि समासं कुर्मः। अलाश्रयो विधिः अल् विधिः, तेन सर्वं सङ्गृहीतं भवति। केवलं सप्तमे समासः आश्रितश्चेत् पञ्चमे यत्र अथवा यत्र अल् परसप्तमी रूपे अथवा क्षम्यतां पञ्चमी रूपेण आश्रित्य यत्र कार्यं विधीयते तत्र स्थानिवद्भावः न स्यात्। यत्र तावत् वर्णस्यैव अल् रूपस्यैव कार्यं भवति स्थानिरूपेण तत्र स्थानिवद्भावः निषिद्धः न स्यात्। केवलं यदि सप्तमी समासः क्रियते अलिविधिः इति, अलिविधिः अल्विधिः क्रियते तत्रापि दोषः। केवलं यदि षष्ठी समासः क्रियते तत्र अलिपरस्य विधिः अथवा अलिपरतः पूर्वस्य विधिः अलः परस्य उत्तरस्य विधिः एतादृशेषु स्थलेषु तावत् स्थानिवद्भावस्य निषेधः न स्यात्। एकस्य आश्रयेण अन्येषां किं भवति, अन्येषां त्यागः कर्तव्यः भवति। अतः एवं समासः कर्तव्यः येन सर्वे सङ्गृहीताः भवन्ति। अलिविधिः अलाविधिः अलः परस्य विधिः अलाविधिः सर्वमिदं सङ्गृहीतं कदा भवति, यदा अलाश्रयो विधिः इति एवं मध्यमपदलोपि समासं कुर्मः तदा। अवगतं वा? उदाहरणरूपेण सर्वं स्पष्टीभवति। उदाहरणरूपेण पश्यामः। अल्विधिः, अल्विधिः इत्यत्र एकस्तावत् अलः परस्य विधिः पञ्चमी, अन्यः अलः विधिः अलः षष्ठी अलः स्थाने विधिः इति, अन्यः अलिविधिः अलिपरतः पूर्वस्य विधिः इति, अन्यः अलाविधिः। एवं सर्वविधसमासः अत्र आश्रितः अस्ति। अलाविधिः इत्युक्ते तृतीया तत्पुरुषः अलाविधिः तृतीया तत्पुरुषः। उदाहरणं पश्यामश्चेत् सर्वं स्पष्टं भवति। पश्यामः उदाहरणम्। अलिविधिः, अलिविधिः इत्यस्य उदाहरणं क इष्टः। अत्र किं भवति, यज इति धातोः क्तप्रत्ययो भवति, एवं वा? यज इति धातोः क्तप्रत्यये कृते वचिस्वपि यजादीनां किति इति सूत्रेण किति परतः यज इत्यस्य सम्प्रसारणं भवति। यकारस्य स्थाने किं भवति सम्प्रसारणम्? इकारः। तदनन्तरं सम्प्रसारणाच्च पूर्वरूप एकादेश। तदनन्तरं जकारस्य किं भवति? भ्रश्च भ्रज सुज मृज इज राज प्राज जिह्रांशः मूर्धन्यकारादेशः। तदनन्तरं ष्टुत्वम् इष्टः इति रूपम्। इष्टः एवम् इष्टः इति रूपम् एवं सिद्ध्यति। इदानीं कः इष्टः इति एकः प्रयोगः। इदनं कः कृतवान्, कः इष्टः इति। कः इष्टः इत्यत्र ककारस्य अनन्तरं विसर्गः अस्ति वा? तस्य अनन्तरं इष्टः इति इकारः। अयम् इकारः कस्य स्थाने आदिष्टः? यकारस्य स्थाने। यकारस्य स्थाने आदिष्टः इकारः स्थानिवत् भवति इति कृत्वा यदि इकारः यकाररूपतां प्राप्नोति तदा किं भवति? हसि च भवति। हसि च इति उत्वं प्राप्नोति। वस्तुतः अत्र किं जातं? सकारस्य स्थाने ऋत्वं भूभगोगपूर्वस्य यत्वे लोपे च कृते क इष्टः इति रूपमस्ति। इदानीं किं जायते? अत्र यकारस्य सम्प्रसारणम् इकारः स्थानिवद्भावेन यकारः यदि भवति तदा हसि च इति उत्वं स्यात्। को यष्टः इति वत् को इष्टः इति स्यात्। यकारः यदि भवति मन्यामहे यजधातोः अथवा यजधातोः न यश इति अन्यः कश्चित् धातुः वर्तते इति मन्यामहे। यष्टः इति रूपे परे को इति रूपं यथा भवति तद्वत् अत्रापि को इष्टः इति अनिष्टं प्रयोगः स्यात्, अनिष्टप्रयोगः स्यात्। अवगतं वा? इदानीम् अत्र अलिविधिः उच्यते। अत्र
आदेशः कुत्र अस्ति? यकारस्य स्थाने इकारः आदिष्टः भवति। स यदि स्थानिवद्भावेन यकारो भवति तस्मिन् परतः पूर्वस्य विधिः क्रियते, तस्य किमपि न भवति। इकारस्य स्थाने इकारः यकारस्य स्थाने आदिष्टः, स्थानिवद्भावेन यकारः यदि भवति तदा तस्मिन् परतः, तस्मिन् स्थानिवद्भावे यकारे परतः, स्थानिवद्भावापन्न यकारे परतः पूर्वस्य सकारस्य किमपि कार्यं भवति। अली विधिः खलु, हसि च इति उत्तमम्। अस्ति वा एवम्? तत्र स्थानिवद्भावः न, अलाश्रयो विधिः, अलाश्रयविधिः कर्तव्ये स्थानिवद्भावः नास्ति। अनल् विधौ इति उच्यमाने स्थानिवद्भावो न भवति। स्थानिवद्भावः नास्ति इति चेत् इ इत्येव तिष्ठति। इ इत्यस्य स्थानिवद्भावेन य इति आदेशः नास्ति, न य इति रूपं नास्ति। क्षम्यताम्। अवगतं वा? हसि च इति उत्वं न भवति। इष्टः इष्ट इत्येव भवति, न तु यष्टः इति भवति। यकारे परे विधीयमानः उत्वम् इदानीम् इकारे परे न भवति स्थानिवद्भावेनापि। स्थानिवद्भावः एव न भवति, निषेधः जायते। अवगतं वा? नाम अत्र यकारः यद् अस्ति तत्र अत्र अल्विधिः स्थानिवद्भावः नास्ति किल? इकारः यकारस्य स्थाने आदिष्टः। स्थानिवद्भावेन यदि यकारः अस्ति इति मन्यामहे तदा किं भवति? हसि च इति उत्वं प्राप्नोति। इदानीम् अलः कार्यं नास्ति, आदेशस्य अनन्तरं पुनः आदेशस्यैव पुनः अन्यत् कार्यं नास्ति, परन्तु तस्मिन् आदेशे कृते स्थानिवद्भावेन तस्मात् ततोपि पूर्वस्य, तस्मिन् परतः पूर्वस्य कार्यं क्रियते। अलि परतः पूर्वस्य विधिः। एवं वा? सत्यम्। अलि परतः पूर्वस्य विधिः। अत्र अल् वर्णः कः? इ। स्थानिवद्भावेन य। तस्मिन् इकारे परे स्थानिवद्भावापन्न यकारे परे पूर्वस्य सकारस्य कार्ये, सकारस्य किमपि कार्यं क्रियते अत्र खलु। हसि च इति उत्तमम्। तत्कर्तव्ये स्थानिवद्भावः नास्ति इति उच्यते। अलिपरतः विधौ कर्तव्ये अत्र स्थानिवद्भावः नास्ति, अनल् विधौ इति निषेधः। अवगतं वा? आं महोदय। अन्यत् अलः परस्य विधिः, यथा द्यौः अन्यत् पन्थाः इति। किं भवति अत्र? दिव इति प्रातिपदिकं, तस्य अनन्तरं सु इति प्रत्ययः। दिव औत् इति सौ परे औकारादेशः क्रियते। दिव औत् सुविभक्तौ परतः वकारस्य स्थाने औकारादेशः क्रियते। किं भवति? दि औ सु अनत् यणादेशः भवति। इकारस्य स्थाने यणादेशः किं भवति? द्यौः इति भवति। इदानीम् अत्र औकारः कस्य स्थाने आदिष्टः अस्ति? वकारस्य स्थाने। स्थानिवद्भावेन यदि सः पुनः वकारः स्यात् तदा हल् स्यात् खलु। हल्न्याभ्यो दीर्घात् सुतस्य। हल्न्याभ्यो दीर्घात् इति सु इत्यस्य लोपः प्राप्नोति। तदिदानीम् अलः परस्य विधिः। अत्र आदेशः अत्र अस्ति, वकारस्य स्थाने आदेशः। कार्यं कुत्र अस्ति? पूर्वत्र नास्ति, परे अस्ति, सुलोपे अस्ति खलु। सुलोपरूपं कार्यम् एतद् न भवति। स्थानिवद्भावेन यदि वकारः अयम् औकारः व अस्ति इति मन्यामहे तदा व्यञ्जनमस्ति इति कारणेन अथवा हल् अस्ति इति कारणेन सु इत्यस्य लोपः प्राप्नोति, तदिदानीं न भवति। अलः परस्य विधौ अपि स्थानिवद्भावः नास्ति, अनल् विधिः, अनल् विधौ। अवगतं वा? आं महोदय।
एवमेव पन्थाः इत्यत्रापि पन्थाः इत्यत्र किमस्ति पथिन् प्लस् सु प्रातिपदिकं पथिन् तस्य पथिमत्रिभुक्षामात् इति सूत्रेण आकारादेशः क्रियते नकारस्य स्थाने आकारादेशः अनन्तरं इतोत्सर्वनामस्थाने इति सूत्रमस्ति इकारस्य पथिन् इति इकारस्य किं भवति अकारादेशो भवति इतः अत् कदा सर्वनामस्थाने किं जायते पथ आ इति तदनन्तरं थोन्तः इति सूत्रमेकं वर्तते तेन थकारस्य अन्थ इति आदेशो भवति पन्थ आ इति एवमस्ति वा पन्थ आ सु एवं स्थिति इदानीम् अयम् आकारः कस्य स्थाने आदिष्टः अस्ति नकारस्य नकारस्य स्थाने स्थानिवद्भावेन यदि पुनः नकारः भवति तर्हि पुनः हलङ्यादिलोपः प्राप्नोति अस्ति वा तदिदानीं न भवति अलः परस्य विधौ कर्तव्ये अपि किं न भवति स्थानिवद्भावः नास्ति अत्र आकारः नकारस्थानिकः स्थानिवद्भावेन हल् इति सुलोपः प्राप्नोति अनल् विधौ इति न भवति अवगतं वा अलः परस्य विधिः तत्रापि अनल् विधौ इति निषेधः इदानीम् अलो विधिः अल् विधिः षष्ठी द्युकामः इति उदाहरणं दिवि कामः अस्य इति अनेकमन्यपदार्थे इति बहुव्रीहिसमासः इदानीं दिव् प्लस् काम एवं स्थितिः कृत् तद्धित समासाश्च इति प्रातिपदिकसंज्ञा कस्य दिवु प्लस् काम संपूर्णस्य कृत् तद्धित समासाश्च संपूर्णस्य प्रातिपदिकसंज्ञा अस्ति प्रातिपदिकसंज्ञायां सत्यां किं भवति मध्यवर्तिनां विभक्तीनां लुक् भवति सुपोधातु प्रातिपदिके प्रत्ययलोपे प्रत्ययलक्षणम् इति कृत्वा अस्य पदसंज्ञापि भवति एवं सर्वमस्ति वा तदनन्तरं किं भवति सुपोधातु प्रातिपदिके सुप् ओ एवं पूर्वपदस्य प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सुबन्तत्वात् पदसंज्ञा इदानीं कुर्मः इदानीं दिव उत् इति एकं सूत्रं वर्तते किं करोति इदं सूत्रम् उकारस्य वकारस्य उकारादेशो भवति कदा उत्तरपदे परतः उत्तरपदं किं पदसंज्ञा क्षम्यताम् उत्तरपदे न पदसंज्ञा अदा द्युभ्याम् इत्यादिषु द्युभ्यां श्रुतं वा द्युभ्यां द्युभिः यदा दिव् इत्यस्य पदसंज्ञा भवति तदा किं भवति उकारादेशो भवति दिव उत् पदसंज्ञा कदा भवति अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति पूर्वस्यापि पदसंज्ञा भवति सुब्लोके सुपः लुकि जाते दिव् इत्यस्य पदसंज्ञा अस्ति अतः उकारादेशो भवति दिव उत् इति इदानीं वकारस्य स्थाने उकारादेशः कृतः द्युकामः इति रूपम् इको यणचि इति सर्वं जायते यणादेशः द्युकामः इति रूपं भवति इदानीं वकारस्थानिकस्य उकारस्य अयम् उकारः कस्य स्थाने अस्ति वकारस्य स्थाने अस्ति एवं वा यदि स्थानिवद्भावेन वकारः एव अयम् उकारः तदा किं भवति ककारे परे अस्य वकारः अस्ति इति कारणेन लोपो व्योर्वलि इति सूत्रं प्राप्नोति अस्ति वा एवम् अत्र स्थानिवद्भावेन यदि उकारः वकारो भवति तस्यैव कार्यं प्राप्नोति अत्र स्थानिवद्भावेन तस्यैव ककारे परे उकारः यदा स्थानिवद्भावेन वकारः अस्ति इति कारणेन तस्य वकारस्यैव लोपः प्राप्नोति लोपो व्योर्वलि इति इदानीम् अलः विधिः अल् विधिः इति आश्रयणे सति अलः स्थाने यदि विधिर्भवति तत्रापि किं न भवति स्थानिवद्भावो न भवति अवगतं वा अनल् विधौ इति निषेधः
अन्यत् इदानीम् अलाविधिः अल्विधिः अल् आश्रितेन गुणधर्मेण निमित्तकः विधिः इत्यर्थः कथमिदम् इति पश्यामः उदाहरणं व्यूढोरस्केन व्यूढोरस्केन तत्र व्यूढम् उरः अस्य यस्य उरः व्यूढं वर्तते बृहद् वर्तते विशालं वर्तते सः व्यूढोरस्कः वृषस्कन्दः दिलीपस्य तथा रघुवंशे अस्ति व्यूढोरस्कौषस्कन्दो सालप्रांशुर्महाभुजः एवं तत्र व्यूढः व्यूढम् उरः यस्य सः व्यूढोरस्कः कथं भवति उरस् शब्दस्य उरः प्रभृतिभ्यः कप् इत्यनेन कप् प्रत्यये कृते व्यूढोरस्कः इति भवति व्यूढ उरस्क व्यूढोरस्क इति रूपम् अवगतं वा इदानीम् अत्र किमस्ति व्यूढ प्लस् उरस् प्लस् कप् एवं स्थितिः अस्ति अस्ति वा एवं व्यूढ पूर्वपदम् उत्तरपदम् उरस् कप् इति समासान्तः प्रत्ययः उरः प्रभृतिभ्यः कप् इति उरः प्रभृतिभ्यः कप् इदानीम् अत्र सकारस्य विसर्गः भवति आदौ उरस् इति सकारस्य विसर्गः भवति विसर्गे जाते किं भवति विसर्जनीयस्य सः इति प्राप्नोति विसर्जनीयस्य सः इति प्राप्नोति पुनः सकारादेशः प्राप्नोति तमपि बाधित्वा गुप्पोः कप्पो च इति जिह्वामूलीयः प्राप्नोति ककारः परे अस्ति खलु तत्स्थाने किं भवति विसर्गः आदौ भवति विसर्गस्य अनन्तरं पुनः तस्य विसर्गस्य सकारादेशः सकारादेशस्य सकारादेशं बाधित्वा किं भवति उरः प्रभृतिभ्यः क्षम्यतां कुप्पोः कप्पो च इति जिह्वामूलीयः प्राप्नोति तमपि बाधित्वा एकं सूत्रमस्ति सोपदादौ इति अपदादौ पदस्य आदौ यदि न भवति सकारः तस्य सकारस्य स्थाने किं भवति तादृशस्य विसर्गस्य क्षम्यतां विसर्गस्य किं भवति सकारादेश एव भवति स्टेप् वदामि आदितः आदौ तावत् विसर्गः सकारस्य विसर्गस्य अनन्तरं तत्स्थाने विसर्जनीयस्य सः इति सकारादेशः प्राप्तः तं बाधित्वा कुप्वोः कप्पो च इति प्राप्तः जिह्वामूलीयः तमपि बाधित्वा पुनः सकारादेशः अपदादौ विद्यमानस्य सकारस्य विसर्जनीयस्य किं भवति सकारादेशो भवति प्रथमसोपाने कथं विसर्गः भवति तत्र प्रातिपदिकम् उरस् इति किल सत्यं तस्य सकारान्तं पदम् अस्ति खलु ओ अस्तु अस्तु सकारान्तं विसर्ग खरवसानयोः रुत्वं विसर्गः सर्वं भवति तत्र विसर्गे कृते किं भवति खर् परे अस्ति खलु पदान्तमपि नास्ति खर् परे अस्ति खलु खरवसानयोर्विसर्जनीयः इत्यत्र अवसानं नास्ति खर् परकत्वम् अस्ति हरिपरतः विसर्गः भवति नाम ऋत्वं भवति तदनन्तरं तस्य विसर्गः भवति तस्य विसर्गस्य अपि पुनः सकारादेशो भवति तस्य विसर्जनीयस्य सकारादेशे प्राप्ते तं बाधित्वा कुप्पोः कप्पो च तमपि बाधित्वा पुनः सकारादेशः सोपदादौ इति सूत्रेण विसर्गस्य सकारादेशः विधीयते इदानीम् अयं व्यूढोरस्क इति भवति एवं वा व्यूढोरस्क व्यूढोरः इति प्राप्ते व्यूढोरस्क इति भवति इदानीम् अयं सकारः कस्य स्थाने आदिष्टः विसर्ग सकारस्य स्थाने विसर्जनीयस्य स्थाने विसर्जनीयस्य स्थाने विसर्गस्य स्थाने आदिष्टः अयं विसर्गः वर्णः अस्ति वा वर्णः अस्ति नास्ति खलु वर्णः नास्ति ओके वर्णरूपेण तस्य परिगणनं नास्ति खलु उकारः वर्णः अयोगवाहः अयं विसर्गस्तावत् अयोगवाहः
गुणरूपेण तिष्ठति खलु। हा, यस्य कस्यापि वर्णस्य गुणरूपेण तिष्ठति अयोगवाहः। एवं उकारस्यापि अह, इकारस्यापि इहि, उकारेण सह उः, एवं सर्वैः वर्णैः सह अयोगवाहः तिष्ठति खलु। अतः अयं साक्षात् वर्णः इति वक्तुं न शक्यते, वर्णधर्मः इति वक्तुं शक्यते, अथवा गुणः अथवा धर्मः इति वक्तुं शक्यते। अतः तत्र तत्स्थाने आदिष्टः सकारः, विसर्जनीयस्य स्थाने आदिष्टः सकारः। अस्य विसर्जनीयस्य अट् इति संज्ञा अस्ति। अयोगवाहानाम् अट्सूपदेशः कर्तव्यः इति तत्र हयवरट् इति तत्र पठितम् अस्माभिः। हयवरट् इति प्रत्याहाराणाम् अध्ययनसन्दर्भे तत्र एतेषाम् अयोगवाहानां कुत्र उपदेशः कर्तव्यः इति प्रश्नः आगतः। अयोगवाहाः ये सन्ति, जिह्वामूलीया, उपध्मानीयः, विसर्गः, एतेषां कुत्र पाठः? अयि उण् इत्यत्र तेषां पाठः नास्ति। अयि उण् इति आरभ्य लण् इति सूत्रपर्यन्तं कुत्रापि तेषां पाठः नास्ति। तर्हि तेषां कुत्र पाठः कर्तव्यः इति चेत् अयोगवाहानाम् अट् इति प्रत्याहारे तेषां पाठः कर्तव्यः। तेन किं भवति? नत्वं प्राप्नोति इति सिद्धि। कथमिदं पश्यामः। इदानीं व्योढोरस्क इति पदस्य अनन्तरम्, इति शब्दस्य अनन्तरं, प्रातिपदिकस्य अनन्तरं टा इति तृतीया विभक्तिः क्रियते। टा इत्यस्य इनादेशः जायते व्योढोरस्केन इति रूपम्। एवं वा? इदानीं तत्र रेफः अत्र वर्तते वा? रकारः रेफः। रेफः, रेफस्य अनन्तरं नकारः वर्तते वा? साक्षात् अनन्तरं नास्ति, व्यवहितं वर्तते। तथापि व्यवायेपि यद्यपि अयं व्यवहितः, परन्तु अयं सकारः विसर्जनीयस्य स्थाने उपदिष्टः अथवा आदिष्टः। स्थानिवद्भावेन यदि विसर्गः भवति, अयं सकारः विसर्गरूपेण तिष्ठति, तदा अट् अस्यापि संज्ञा भवति, अट् रूपेण भवति अयं सकारः, अट् रूपतां प्राप्नोति। एवं च अट् कूपु आङ् नुं व्यवाये अपि किं भवति? नकारस्य णत्वं भवति। एवमस्ति वा? सत्यम्। एवं च अला विधिः भवति। गुणधर्मेण आश्रयते खलु विसर्गः, वर्णरूपेण नास्ति, गुणरूपः, गुणधर्मः विसर्जनीयः इति। तम् आश्रित्य साक्षात् विधिर्नास्ति। अत्र तु निमित्तं रेफः, स्थाने न नकारः णत्वं प्राप्नोति। अत्र तावत् गुणरूपेण आश्रयते अट्, अट्त्वम्। अस्ति वा एवम्? तत्रापि अल्विधिर्भवति, अनल्विधौ इति कृत्वा तत्र निषेधः भवति। नो चेत् अत्र किं स्यात्? विसर्गस्य स्थानिकस्य सकारस्य स्थानिवद्भावेन विसर्गत्वं स्यात्, तदा अयोगवाहानाम् अट्सूपदेशकार्यः इति अट्कुप्वाङ् विवायेपि इति णत्वं प्राप्नोति। तदिदानीम् अनल्विधौ इति निषेधात् न भवति। अलाविधिः अल्विधिः, न अल्विधिः अनल्विधिः इति स्थानिवद्भावस्य निषेधात् न णत्वं। व्योढोरस्केण इति न भवति, व्योढोरस्केन इत्येव तिष्ठति। अवगतं वा? एवं च सर्वविधसमासः अत्र आश्रियते, अतः अत्र मध्यमपदलोपी समासः आश्रितः। अलाश्रयो विधिः अल्विधिः, न अल्विधिः अनल्विधिः। अतः दलकृत्यासु अनल्विधौ इति किम्? द्युपथि इत्यादेशाः न स्थानिवत् भवन्ति। द्युपथि इत्यादेशाः, त्यादेशः, क्षम्यतां, द्युपथि अन्त्य, त्य इति आदेशः किं न भवति? त्यदादेशः, क्षम्यतां, द्युपथि त्यद आदेशाः न स्थानिवत् भवन्ति। उदाहरणं द्यौः
पंथाः सः इति। अत्र सः इत्यत्र स एव तदेव कार्यं। स इत्यस्य स्थाने किमस्ति? पूर्वं तद् इति खलु रूपं। तद् हाँ, तद् इत्यस्य सुबन्तस्य तद् इत्यस्य पुल्लिङ्गे एकवचनं प्रथमाविभक्तौ सः इति रूपं। सः तौ ते। तत्र तद् इति प्रातिपदिकं। तद् इत्यस्य सुपरतः किं भवति? त्यदादीनामः इति यदादीनामः। तदनन्तरं तदोसः सौ अनन्त्ययोः इति सूत्रेण सकारादेशः क्रियते। तकारस्य सकारादेशः तदोसः सावनन्त्ययोः इति सूत्रेण सः इति रूपं भवति। इदानीं योऽयम् अकारादेशः क्रियते, सः कस्य स्थाने भवति? त्यदादीनामः तद् शब्दस्य दकारस्य स्थाने, अलोन्त्यस्य। अलोन्त्यस्य दकारस्य स्थाने विधीयमानः अकारादेशः सः स्थानिवत् भवति चेत् तदा कः दोषः? सकारस्य लोपः, सुप् इत्यस्य लोपः। तदेव द्यौः पन्थाः इत्यादिषु ये दोषाः परिगणिताः स एव दोषः सः इत्यत्रापि तदेव उच्यते। द्युपथि त्यदादेशाः न स्थानिवत् भवन्ति, तेन सु इत्यस्य लोपः न भवति। एकम् उदाहरणं प्रदर्शितं। तत्र व्याख्याकारैः एतत् सर्वम् अलिविधिः, अलाविधिः, अलः परस्य विधिः, अलः स्थाने विधिः इति सर्वं तत्र व्याख्याकारैः उदाहरणानि प्रदर्शितानि। मूले तावत् काशिकावृत्तौ तावत् अनल्विधौ इति किं? द्युपथि त्यदादेशाः न स्थानिवत् भवन्ति, तेन सु इत्यस्य लोपः न भवति। अत्र तावत् पंचमी तत्पुरुषस्य उदाहरणं प्रदर्शितम्। अलः परस्य विधिः इति। अवगतं वा? अवगतं वा? अवगतं महोदय, अवगतम्। अस्तु। नाम वृत्तिकारः एकमुदाहरणम् एकरूपम् उदाहरणं दर्शयति इति कृत्वा अन्येषां तत्र अवकाशः नास्ति इति न मन्तव्यं। सूत्रकारः वृत्तिकारः केवलम् अलः परस्य विधिः इत्यस्यैव उदाहरणं प्रदर्शयति। तेन अलाविधिः, अलः स्थाने विधिः, अलिपरतः पूर्वस्य विधिः इत्यादिषु नाम वृत्तिकारस्य आशयः नास्ति इति न मन्तव्यम्। उदाहरणम् एकं प्रदर्शयति। अवगतं वा? आं महोदय। उदाहरणस्य दिङ्मात्रं दर्शयति। एवं भवति। अत्र हलङ्याभ्यो दीर्घात् सुतस्य प्रकृतं हल् इति सुलोपो न भवति। अवगतं वा? आं महोदय। इदं सूत्रम् अत्र सम्पन्नं भवति। अनल्विधौ इति। स्थानिवत् आदेशः अनल्विधौ। प्रष्टव्यं किमपि अस्ति वा? यदि वयं केवलं सिद्धान्तकौमुदीं पठामः, सिद्धान्तकौमुदी मध्ये तावत् अस्य सूत्रस्य महान् व्याख्यानं नास्ति, महद्व्याख्यानं नास्ति। किमस्ति तत्र वृत्तिः? वृत्तिः का अत्र सिद्धान्तकौमुदी मध्ये? आदेशस्थानिवत् स्यात् न तु स्थान्यलाश्रय विधौ इति उक्तम्। एतावदेव वर्तते सूत्रं। तस्य अनन्तरं किं किं तत्र उदाहरणं किं, प्रत्युदाहरणं किं, यदि इदं पदं न स्यात् तर्हि कः दोषः स्यात्, तत्र अनल्विधौ इत्यत्र समासः कतिविधः आश्रितः इत्यादि सर्वं तत्र व्याख्यानं न कृतं। परन्तु काशिकावृत्तौ एतत् सर्वं प्रदर्श्यते। अतः अस्य स्थानं महद्वर्तते। काशिकावृत्तेः अध्ययनम् एवमर्थं करणीयं, नो चेत् तत्र विशिष्य ज्ञानं सूत्रस्य न भवति। तदनन्तरम् उत्तरग्रन्थेषु तत्र अस्ति, यद्यपि प्रौढमनोरमा लघुशब्देन्दुशेखरे तावत् वर्तते, परन्तु वृत्तौ एव तावत् सर्वे शङ्काः, सर्वाः शङ्काः तावत् न समाहिताः भवन्ति। अत्र काशिकावृत्तौ तावत् तथा अस्ति। काशिकावृत्तौ तावत् सर्वेषां समाधानं, सर्वासां शङ्कानां समाधानं तावत् उच्यते। अतः इदं विशिष्टम्। अस्तु,
धन्यवादः। अत्र कक्षां परिसमापयामः। धन्यवादः।